Namaste. I'm going to render a shloka. The rendition is given by Appaya Dikshadhar. It is in Sanskrit and the composition is in the praise of goddess Durga. It is called Durga Chandra Kalastuti. वेदो हरीश्वरस्तुत्यां विहत्रीं विन्द्यभूतरे हरप्राणेश्वरीं वन्दे हन्त्रीं विबुधविद्विषाम् अभ्यर्थनेन सरसेरुगसम्भवस्य त्यक्तोदिता भगवदक्षपितानलीलां विश्वेश्वरी विपदमागमने पुरस्तात् माता ममास्तु मधुकैडभयोर्निहन्त्री प्राङ्निर्जरेषु निहितेन शक्तिलेशैः एकीभवद्भिः दुरिताखिल लोकगुप्त्यै सम्पन्नशस्त्रनिकरा च तथायुधस्थैः माता ममास्तु महिषान्तकरी पुरस्तात् प्रालेयशैलधनिया तनुकान्तिसम्पत् कोशोदिता कुवलयच्च विचारुदेह नारायणी नमतभीप्सितकल्पवल्ली सुप्रीतिमावहतु शुम्भनिशुम्भहन्त्री विश्वेश्वरीति महिषान्तकरीस्ति यस्याः नारायणीत्यपि च नामभिरङ्गितानि सूक्तानि पङ्कजभुवाच सुरश्रिभिश्च दृष्टानि पावकमुखैश्च शिवां भजेताम् उत्पत्तिदैत्यहननस्तमनात्मकानि संरक्षकान् अखिलभूतहिताय यस्याः सूक्तान्यशेषनिगमान्तवितः पठन्ति तां विश्वमातरमजस्रमविष्टवीमि ये वै प्रचित्त पुनरुत्थितशुम्भमुख्यैः दुर्भिक्षघोरसमयेन च कारितासु आविष्कृता त्रिजगदार्तिस्वरूपभेदाः तैरम्बिका समभिरक्षद मां विपद्यः सूक्तं यदीयमरविन्दभवादिदृष्टम् आवक्त्यदेव्यनुपतं सुरतः समाधिः द्वावप्यवाप अपुरभीष्टमनन्यलभ्यं ताम् आदिदेवतरुणीं प्रणमामि देवीं माहिष्मतीतनुभवं च रुरुं च हन्तुम् आविष्कृतैर्निजरसाधवतारभेदैः अष्टादशाहतनवाहतकोटिसङ्ख्यैः अम्बा सदा समभिरक्षतु मां विपद्यः एतच्चरित्रमखिलं लिखितं हि यस्याः सम्पूजितं सदन एव निवेशितं वा दुर्गं च तारयेत दुस्तरमप्यशेषं श्रेयप्रयच्छति सर्व उमां भजेतां यत्पूजनमस्कृति नमस्कृतिभिर्भवन्ति प्रीता पितामहरमेश्वरयाश्रयोऽपि तेषामपि स्वगुणैर्दततीं वपुंषीं ताम् ईश्वरस्य तरुणीं शरणं प्रपद्ये कान्तारमद्य दृढलग्नवयावसन्नाः मग्नाश्च वारिधिजले रिपुभिश्च रुद्धाः यस्या प्रपद्य चरणौ विपदस्तरन्ति सा मे सदास्तु हृदि सर्वजगत्सवित्री वन्दे वधे महति मृत्युभये प्रत्यक्षे वित्तक्षये च विविधे च महोपतापे यत्पादपूजनमिह प्रतिहारमाहुः सा मे समस्तजननी शरणं भवानी भाणासुरप्रहितपन्नकबन्धमोक्षः तद्बाहुदर्पदलनादुषयाश्च योगाः प्राद्युम्निनादृतमलभ्यत यत्प्रसादात् सा मे शिवा सकलमप्यशुभं शृणोतु पापः पुलस्य तनरः पुनरुत्थितो माम् अद्यापि अद्धर्तुमयमागत इत्युदीतं यत्सेवनेन भयमिन्दिरयावधूतं ताम् आदिदेवतरुणीं शरणं गतोऽस्मि यद्ध्यानजं सुखमवाप्य अनन्तपुण्यैः साक्षात्तमच्युतपरिग्रहमाश्ववापुः गोपाङ्गनाखिलकदर्शनपुण्यमास्त्रात् सा मे सदा भगवती भवतु प्रसन्ना रात्रिं प्रपद्य यदि मन्त्रविदप्रसन्नान् उद्बोध्य मृत्यवधि मन्ये प्रलये प्रलोभ्य बुद्ध्वा च तद्विमुखतां प्रथमं नयन्तीम् आकाशमादिजननीं जगदं भजेतां देशे कालेषु दुष्टेषु देवी चन्द्रकलास्तुतिः सन्धयोरनुसन्धेया सर्वापद्विनिवृत्तये. The great saint Paramacharya of Kanchi, which is called as Mahapariva, has mentioned that chanting of the last stanza, Ratrim Prabhadya idi mantra vida prasanna Udbhodya mrityavadi manye pralay pralobhya Buddha cha datvi mugatam pradamam nayantim tam akashajani jananim jagadam bhajetam. This is the concise of the whole of the shloka, which is again a synopsis of Devi Mahatmyam. Everybody would have heard about Durga Saptashati. Saptashloki is there, which is a precise or a précis form of
Durga Saptasati, but Mahaperiva of the great sage of Kanchi has mentioned that chanting of Ratrim Prabhadya saves us and protects us in all sort of situations and calamities. Namaste.